ॐ अथ श्री नीलसरस्वती स्तोत्रम्। श्रीगणेशाय नमः। घोररूपे महारावे सर्वशत्रुवशङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्, त्राहि मां शरणागतम्। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम्, त्राहि मां शरणागतम्। जटाजूटसमायुक्ते लोलजिह्वानुकारिणी द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम्, त्राहि मां शरणागतम्। सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते, दृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम्, त्राहि मां शरणागतम्। जडानां जडतां हन्ति भक्तानां भक्तवत्सले मूढताहर मे देवी त्राहि मां शरणागतम्, त्राहि मां शरणागतम्। ह्रूङ्कारमये देवी बलिहोमप्रिये नमः। उग्रतारे नमस्तुभ्यं त्राहि मां शरणागतम्, त्राहि मां शरणागतम्। बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे, कुबुद्धिं हर मे देवी त्राहि मां शरणागतम्, त्राहि मां शरणागतम्। इन्द्रादिदेव सद्वृन्द वन्दिते करुणामयी तारे तारादिनास्थास्ये त्राहि मां शरणागतम्। इन्द्रादिदेव सद्वृन्द वन्दिते करुणामयी तारे तारादिनाथास्ये त्राहि मां शरणागतम्, त्राहि मां शरणागतम्। अथ फलश्रुतिः। अष्टम्यां च चतुर्दश्यां नवम्यां यः पठेन्नरः षण्मासैः सिद्धिमाप्नोति नात्र कार्या विचारणा। मोक्षार्थी लभते मोक्षं धनार्थी धनमाप्नुयात् विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम्। इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा च जायते। पीडायां वापि संग्रामे जप्येदाने तथा भये य इदं पठति स्तोत्रं शुभं तस्य न संशयः। स्तोत्रेणानेन देवेशि स्तुता देवीं सुरेश्वरीम् सर्वकाममवाप्नोति सर्वविद्यानिधिर्भवेत्। इति ते कथितं दिव्यं स्तोत्रं सारस्वतप्रदम्। अस्मात् परतरं नास्ति स्तोत्रं तन्त्रे महेश्वरी। इति बृहन्नीलतन्त्रे द्वितीये पटले तारिणी नीलसरस्वती स्तोत्रं समापूर्णम्। ॐ अथ श्री अगस्त्यमुनिप्रोक्तं श्री सरस्वती स्तोत्रम्। श्री गणेशाय नमः। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिनिभैरक्षमालां दधाना हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण। भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना। सुरासुरासेवितपादपङ्कजा करे विराजत्कमनीयपुस्तका विरिञ्चि पत्नी कमलासनस्थिता सरस्वती नृत्यतु वाचि मे सदा। सरस्वती सरसिजकेसरा प्रभा तपस्विनी सितकमलासनप्रिया घनस्तनी कमलविलोललोचना मनस्विनी भवतु वरप्रसादिनी। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। सरस्वती नमस्तुभ्यं सर्वदेवी नमो नमः। शान्तरूपे शशिधरे सर्वयोगे नमो नमः। नित्यानन्दे निराधारे निष्कलायै नमो नमः। विद्याधरे विशालाक्षि शुद्धज्ञाने नमो नमः। शुद्धस्फटिकरूपाये सूक्ष्मरूपे नमो नमः। शब्दब्रह्मे चतुर्हस्ते सर्वसिद्ध्यै नमो नमः। मुक्तालङ्कृत सर्वाङ्गे मूलाधारै नमो नमः। मूलमन्त्रस्वरूपायै मूलशक्त्यै नमो नमः। मनोमयि महायोगे वागीश्वरि नमो नमः। वाण्ये वरदहस्तायै वरदायै नमो नमः। वेद्यायै वेदरूपायै वेदान्तायै नमो नमः। गुणदोषविवर्जिन्यै गुणनित्यै नमो नमः। सर्वज्ञाने सदानन्दे सर्वरूपे नमो नमः। सम्पन्नायै कुमार्यै च सर्वज्ञायै नमो नमः। योगरूपे रमादेव्यै योगानन्दे नमो नमः। दिव्यज्ञायै त्रिनेत्रायै दिव्यमूर्त्यै नमो नमः। अर्धचन्द्रजटाधारी चन्द्रबिम्बे नमो नमः। चन्द्रादित्यजटाधारी चन्द्रबिम्बे नमो नमः। अणुरूपे महारूपे विश्वरूपे नमो नमः। अणिमाद्यष्टसिद्धायै आनन्दायै नमो नमः। ज्ञानविज्ञानरूपायै ज्ञानमूर्ते नमो नमः। नानाशास्त्रस्वरूपायै नानारूपे नमो नमः। पद्मदे पद्मवंशे च पद्मरूपे नमो नमः। परमेष्ठे परामूर्त्यै नमस्ते पापनाशिनी। महादेव्यै महाकाल्यै महालक्ष्म्यै नमो नमः। ब्रह्मविष्णुशिवाख्यायै ब्रह्मणायै नमो नमः। कमलाकरपुष्पा च कामरूपे नमो नमः। कपाली कर्मदीप्तायै कर्मदायै नमो नमः। सायं प्रातः पठे नित्यं षण्मासात् सिद्धिरुच्यते। चोरव्याघ्रभयं नास्ति पठतां शृणुतामपि। इत्थं सरस्वती स्तोत्रम् अगस्त्यमुनिवाचकम्। सर्वसिद्धिकरं नृणां सर्वपापप्रणाशनम्। सर्वपापप्रणाशनम्। सर्वपापप्रणाशनम् इति अगस्त्यमुनिप्रोक्तं सरस्वती स्तोत्रं सम्पूर्णम्। अथ श्री सरस्वती स्तोत्रम्। रविरुद्रपितामह विष्णुनुतं हरिचन्दन कुङ्कुम पङ्कयुतं। रविरुद्रपितामह विष्णुनुतं हरिचन्दन कुङ्कुम पङ्कयुतं। मुनिवृन्द गणेन्द्र समानयुतं तव नौमि सरस्वती पादयुगम्। शशिशुद्ध सुधाहिमधामयुतं शरदं वरबिम्ब समानकरं। बहुरत्न मनोहर कान्तियुतं तव नौमि सरस्वती पादयुगम्। कनकाब्ज विभूषित भीतियुतं भवभाव विभावित भिन्न पदं। प्रभुचित्त समाहित साधु पदं तव नौमि सरस्वती पादयुगम्। भवसागर मज्जन भीतिनुतं प्रतिपादित सन्तति कारमिदं। विमलादिक शुद्ध विशुद्ध पदं तव नौमि सरस्वती पादयुगम्। मतिहीन जनाश्रय पारमिदं सकलागम भाषित भिन्न पदं। परिपूरित विश्वमनेक भवं तव नौमि सरस्वती पादयुगम्। परिपूर्ण मनोरथ धाम निधिं परमार्थ विचार विवेक विधिं। सुरयोषित सेवित पादतमं तव नौमि सरस्वती पादयुगम्। सुरमौलिमणिद्युतिशुभ्रकरं विषयादिमहाभयवर्णहरं। निजकान्तिविरायित चन्द्रशिवं तव नौमि सरस्वती पादयुगम्। गुणनैककुलस्थितिभीतिहरं। पदम् कमलोदर कोमल पादतलम् तव नौमि सरस्वती पादयुगम् तव नौमि सरस्वती पादयुगम्। ॐ अथ श्री नीलसरस्वती स्तोत्रम्। श्रीगणेशाय नमः। घोररूपे महारावे सर्वशत्रुवशङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम् त्राहि मां शरणागतम्। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम् त्राहि मां शरणागतम्। जटाजूटसमायुक्ते लोलजिह्वानुकारिणी द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम् त्राहि मां शरणागतम्। सौम्यरूपे घोररूपे चण्डरूपे नमोऽस्तु ते दृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम् त्राहि मां शरणागतम्। जडानां जडतां हन्ति भक्तानां भक्तवत्सले मूढताहर मे देवी त्राहि मां शरणागतम् त्राहि मां शरणागतम्। ह्रूङ्कारमये देवी बलिहोमप्रिये नमः। उग्रतारे नमस्तुभ्यं त्राहि मां शरणागतम् त्राहि मां शरणागतम्। बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे कुबुद्धिं हर मे देवी त्राहि मां शरणागतम् त्राहि मां शरणागतम्। इन्द्रादिदेव सद्वृन्द वन्दिते करुणामयी ताने तारादिनास्थास्ये त्राहि मां शरणागतम्। इन्द्रादिदेव सद्वृन्द वन्दिते करुणामयी तारे तारादिनाथास्ये त्राहि मां शरणागतम् त्राहि मां शरणागतम्। अथ फलश्रुतिः। अष्टम्यां च चतुर्दश्यां नवम्यां यः पठेन्नरः षण्मासैः सिद्धिमाप्नोति नात्र कार्या विचारणा। मोक्षार्थी लभते मोक्षं धनार्थी धनमाप्नुयात् विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम्। इदं स्तोत्रं पठेद्यस्तु सततं श्रद्धयान्वितः तस्य शत्रुक्षयं याति महाप्रज्ञा च जायते। पीडायां वापि संग्रामे जप्येदाने तथा भये य इदं पठति स्तोत्रं शुभं तस्य न संशयः। स्तोत्रेणानेन देवेशि स्तुता देवीं सुरेश्वरीं सर्वकाममवाप्नोति सर्वविद्यानिधिर्भवेत्। इति ते कथितं दिव्यं स्तोत्रं सारस्वतप्रदम्। अस्मात् परतरं नास्ति स्तोत्रं तन्त्रे महेश्वरी। इति बृहन्नीलतन्त्रे द्वितीये पटले तारिणी नीलसरस्वती स्तोत्रं समावृणम्। ॐ अथ श्री सरस्वती स्तोत्रम्। या कुन्देन्दु तुषारहार धवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। आशासुराशि भवदङ्गवल्ली भासैव राशीकृतदुग्धसिन्धुं मन्दस्मिते निन्दितशारदेन्दुं वन्दे रविन्दासनसुन्दरि त्वां। शारदा शारदाम्भोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात्। सरस्वतीं च तां नौमि वाग्विष्टात्रिदेवताम् देवत्वं प्रतिपद्यन्ते यदनुग्रहतो जनाः। पातु नो निकषग्रावामधिहें नः सरस्वती प्राज्ञेतरपरिच्छेदं वचसैव करोति या। शुक्लां ब्रह्म विचारसार परमाम् आद्यां जगद्व्यापिनीं वीणा पुस्तकधारिणीमभयदा जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां। वीणाधरे विपुलमङ्गलदानशीले भक्तार्तिनाशिनि विरञ्चि हरीश वन्दे कीर्तिप्रदेऽखिलमनोरथदे महारे विद्याप्रदायिनि सरस्वति नौमि नित्यम्। श्वेताब्जपूर्णविमलासन संस्थितेः श्वेताम्बरावृत मनोहर मञ्जुगात्रे उद्यन्मनोज्ञसित पङ्कज मञ्जुलास्ये विद्याप्रदायिनि सरस्वति नौमि नित्यम्। मातस्त्वदीय पद पङ्कज भक्तियुक्ता ये त्वां भजन्ति निखिलान् परान् विहाय ते निर्जरत्वमिह यान्ति कलेवरेण भुवन्निवायुगगनाम्बुविनिर्मितेन। मोहान्धकार भरिते हृदये मदीये मातः सदैव कुरु वासमुदार भावे स्वीयाखिलावयव निर्मल सुप्रभाभिः शीघ्रं विनाशय मनोगतमन्धकारम्। ब्रह्मा जगत्सृजति पालयतेन्दिरेशः शम्भुर्विनाशयति देवि तव प्रभावैः। न स्यात् कृपा यदि तव प्रकट प्रभावे न स्युः कथञ्चिदपि ते निज कार्यदक्षाः। लक्ष्मीर्मेधाधरा पुष्टिर्गौरी तुष्टिप्रभा धृतिः एताभिः पाहि तनुभिरष्टाभिर्मां सरस्वती। सरस्वत्यै नमो नित्यं भद्रकाल्यै नमो नमः। वेद वेदान्त वेदाङ्ग विद्यास्थानेभ्य एव च सरस्वती महाभागे विद्ये कमललोचने विद्यारूपे विशालाक्षि विद्यां देहि नमोऽस्तु ते। यदक्षरं पदं भ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरी। ॐ अथ श्री अगस्त्यमुनि प्रोक्तं श्री सरस्वती स्तोत्रम्। श्री गणेशाय नमः। या कुन्देन्दु तुषारहार धवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युत शङ्कर प्रभृतिभिर्देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। दोर्भिर्युक्ता चतुर्भिस्फटिकमणिनिभैरक्षमालां दधाना हस्तेनैकेन पद्मं सितमपि च शुकं पुस्तकं चापरेण। भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना। सुरासुरासेवितपादपङ्कजा करे विराजत्कमनीयपुस्तका विरिञ्चि पत्नी कमलासनस्थिता सरस्वती नृत्यतु वाचि मे सदा। सरस्वती सरसिज केसरा प्रभा तपस्विनी सितकमलासनप्रिया घनस्तनी कमलविलोललोचना मनस्विनी भवतु वरप्रसादिनी। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। सरस्वती नमस्तुभ्यं सर्वदेवी नमो नमः। शान्तरूपे शशिधरे सर्वयोगे नमो नमः। नित्यानन्दे निराधारे निष्कलायै नमो नमः। विद्याधरे विशालाक्षि शुद्धज्ञाने नमो नमः। शुद्धस्फटिकरूपाये सूक्ष्मरूपे नमो नमः। शब्दब्रह्मे चतुर्हस्ते सर्वसिद्ध्यै नमो नमः। मुक्तालङ्कृत सर्वाङ्गे मूलाधारै नमो नमः। मूलमन्त्रस्वरूपायै मूलशक्त्यै नमो नमः। मनोमयि महायोगे वागीश्वरि नमो नमः। वाण्ये वरदहस्तायै वरदायै नमो नमः। वेद्यायै वेदरूपायै वेदान्तायै नमो नमः। गुणदोषविवर्जिन्यै गुणनित्यै नमो नमः। सर्वज्ञाने सदानन्दे सर्वरूपे नमो नमः। सम्पन्नायै कुमार्यै च सर्वज्ञायै नमो नमः। योगरूपे रमादेव्यै योगानन्दे नमो नमः। दिव्यज्ञायै त्रिनेत्रायै दिव्यमूर्त्यै नमो नमः। अर्धचन्द्रजटाधारी चन्द्रबिम्बे नमो नमः। चन्द्रादित्यजटाधारी चन्द्रबिम्बे नमो नमः। अणुरूपे महारूपे विश्वरूपे नमो नमः। अणिमाद्यष्टसिद्धायै आनन्दायै नमो नमः। ज्ञानविज्ञानरूपायै ज्ञानमूर्ते नमो नमः। नानाशास्त्रस्वरूपायै नानारूपे नमो नमः। पद्मदे पद्मवंशे च पद्मरूपे नमो नमः। परमेष्ठे परामूर्त्यै नमस्ते पापनाशिनी। महादेव्यै महाकाल्यै महालक्ष्म्यै नमो नमः। ब्रह्मविष्णुशिवाख्यायै ब्रह्मणायै नमो नमः। कमलाकरपुष्पा च कामरूपे नमो नमः। कपाली कर्मदीप्तायै कर्मदायै नमो नमः। सायं प्रातः पठे नित्यं षण्मासात् सिद्धिरुच्यते। चोरव्याघ्रभयं नास्ति पठतां शृणुतामपि। इत्थं सरस्वती स्तोत्रम् अगस्त्यमुनिवाचकम्। सर्वसिद्धिकरं नृणां सर्वपापप्रणाशनम्। सर्वपापप्रणाशनम्। सर्वपापप्रणाशनम् इति अगस्त्यमुनिप्रोक्तं सरस्वती स्तोत्रं सम्पूर्णम्।